न्नुदहार्यः उतैनम् विश्वाभूतानि सदृशो मृडयातिनः नमो अस्तु नीलग्रीवाय सहस्राक्षाय मीनुषे अथो ये अस्य सत्त्वानो हन्तेभ्यो करन्नमः प्रमुञ्च धन्वनस्त्वमुभयोरात्म्योर्जाम् याश्च ते हस्तैषवः पराता भगवो वप अपतत्यधनिष्टुवगुम् सहस्राक्षशते सुधे यशीर्यशल्यानामुखा शिवो नः सुमना भव वेद्यन्दनोः कपर्दिनो विशल्यो वाणवागुम् उदा अनेशन्नस्येषव आभुरस्य निषङ्गतिः याते हेतिर्मेणिष्टमहस्ते बभूवते धनुः तयास्मान् विश्वतस्त्वमयक्ष्मया परिपूज नमस्ते अस्त्वायुधाय नादताय धृष्णवे उभाभ्यामुदते नमो बाहुभ्याम् तव धन्वने परिते धन्वनो हेतिरस्मान् विनक्तु विश्वतः अथो येषु विस्तभारे अस्मन्निधेयिताम् श्रीशम्भवे नमः नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः नमो हिरण्यवाहवे सेनान्ये दिशाम् च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनाम् पतये नमो नमः